ॐ स्तुहि श्रुतं गर्तसदं जनानां राजानं भीमम् उपहत्नुमुग्रम् मृडाजरित्रे रुद्रस्तवानो अन्यमस्मत्ते निवपन्तु सैन्यम्। सरस्वतीं देवयन्तो हवन्ते सरस्वतीमध्वरेतायमाने सरस्वतीं सुकृतो हवन्ते सरस्वती दाशुषे वार्यं दात्। सरस्वतीं पितरो हवन्ते दक्षिणायज्यम् अभिनक्षमाणाः। आसद्यास्मिन् बर्हिषि मादयध्वं मनमीवा इष आधेहि अस्मे। सरस्वती या सरथं ययाथोक्थैः स्वधाभिर्देवी पितृभिर्मदन्ती। सहस्रार्घमिडो अन्त्रभागं रायस्पोषं यजमानाय धेहि। ॐ उदीरतामवर उत्परास उन्मध्यमा पितरः सौम्यासः असुम्य ईयुरवृकारितज्ञास्तेनोऽवन्तु पितरो हवेषुः। आहं पितॄन् सुविदत्रामवित्सीनपातं च विक्रमणं च विष्णो बर्हिषदो ये स्वधया सुतस्य भजन्त पित्वस्त इहागमिष्ठाहम्। ॐ इदं पितृभ्यो नमो अस्तु अद्य ये पूर्वासो ये अपरास ईयो ये पार्थिवे रजस्या निषत्ता ये वा नूनं सुवृजना सुदिक्षुः। मातलीकव्यैर्यमो अङ्गिरोभिर्बृहस्पतिर्ऋक्वभिर्वावृधानः याश्च देवा वावृधुर्ये च देवास्तेनोऽवन्तु पितरो हवेषुः। स्वादुष्किलायं मधुमा उतायं तीव्रः किलायं रसवा उतायम् उतोऽन्वस्य पपिवांसमिन्द्रं न कश्चन सहत आहवेषुः। परेहि वांसं प्रवतो महीरिति बहुभ्यः पन्थामनुपस्पशानम् वैवस्वतं सङ्गमनं जनानां यमं राजानं हविषा सपर्यत। यमो नो गातुं प्रथमो विवेद नैषा गव्यूतिरपभर्तवाौ यत्रा नः पूर्वे पितरः परेतायेना जज्ञाना पथ्या अनुस्वाहा। बर्हिषदः पितर ऊर्तियर्वागिमा वो हव्या चक्रिमा जुषध्वम् त आगतावसा शन्तमेनाधानः शम्यो अरपो दधाप। आच्याजानुदक्षिणतो निषद्येदं नो हविरभिगृह्णन्तु विश्वे माहिंसिष्टपितरः केन चिन्नो यद्व आगः पुरुषता कराम। त्वष्टासु दुहित्रे वहतुं कृणोतु तनेदं विश्वं भुवनं समेति। यमस्य माता पर्यूयमाना मयो जाया विवस्वतो ननाश। ॐ प्रेहि प्रेहि पथिवे पूर्याणे येना ते पुत्रे पूर्वे परेताहम्। उभा राजानौ स्वधया मदन्तौ यमं पश्याशि वरुणं च देवम्। अपेतवीतवि च सर्पतातो अस्मा एतं पितरो लोकमक्रन्। अहोभिरद्भिरक्तुभिर्व्यक्तं यमो ददात्यवसानमस्मै। उशन्तस्त्वे धीमहि उशन्तः समिधीमहि उशन्नुशत आवह पितॄन्हविषे अत्तवे। द्युमन्तस्त्वे धीमहि द्युमन्तः समिधीमहि द्युमान् द्युमत आवह पितॄन्हविषे अत्तवे। अङ्गिरसो न पितरो न भग्वा अथर्वाणो भृगवः सोम्यासः। तेषां वयं सुमतौ यज्ञियानामपि भद्रे सौमनसे स्याम। अङ्गिरोभिर्यज्ञैरेरागहीह यमवैरूपैरिह मादयस्व। विवस्वन्तं हुवे यः पिता ते अस्मिन् बर्हिष्यानिषद्य। इमं यमप्रस्तरमाहिरोहाङ्गिरोभिः पितृभिः संविदानहम्। आत्वा मन्त्रा कविशस्ता वहन्त्वेना राजन्हविषो मादयस्व। इत एत उदारुहन् दिवस्पृष्ठान्यारुहन् प्रभूर्ययो यथा पथा द्यामङ्गिरसो ययोः। ॐ यमाय सोमा पवते यमाय क्रियते हवि। यमं यज्ञो गच्छति अग्निदूतो अलङ्कृतः। यमाय मधुमत्तमं जुहोता प्रचतिष्ठतम्। इदं नम ऋषिभ्यः पूर्वजेभ्यः पूर्वेभ्यः पथिकृद्भ्यः। यमाय घृतवत्पयो राज्ञे हविर्जुहोतनम्। स नो देजीवेश्वाय मे दीर्घमायुः प्रजीवसे। मैनमग्ने विदहो माभिशुशुचो मास्य त्वचं चिक्षिपो मा शरीरम्। श्रुतं यदा करसि जातवेदो अथेनेमन्मेनं प्रहिणुतात् पितॄरूपम्। यदाश्रितं कृणवो जातवेदो अथेमं मेनं परिदत्तात् पितृभ्यः। यदो गच्छाति असुनीतिमेतामथ देवानां वशनिर्भवाति। तिकद्रुकेभिः पवते षडुर्वीरेकमिन्बृहत्। त्रिष्टुं गायत्री छन्दांसि सर्वातायम आहिता अर्पिताम्। सूर्यं चक्षुषा गच्छ वात्ममात्मना ग्रीवं च गच्छ पृथिवीं च धर्मभिः। अपो वा गच्छ यदि तत्र ते हितमोषधीषु प्रतितिष्ठा शरीरैः। अजो भागस्तपसस्तं तपस्वतं ते शोचिस्तपतु तं ते अर्चिः। यास्ते शिवास्तन्वो जातवेदर्ताभिस्महैनं सुकृतामुलोकम्। यास्ते शोचयोरङ्घयो जातवेदो याभिरापृणासि दिवमन्तरिक्षम्। अजं यन्तमनुता समृण्वतां मथेतराभिशिवतमाभिश्रितं कृधि। अवसृज पुनरग्ने पितृभ्यो यस्त आहुतश्चरति स्वधावान्। आयुर्वसान उपयातु शेषः संगच्छतां तन्वा सुवर्चाम्। अतिद्रवश्वानौ सारमेयौ चतुरक्षौ सबलौ साधुना पथाम्। अधा पितॄन् सुविदत्राम् अपि हि यमेन ये सदमादं वदन्ति। यौ ते श्वानौ यमरक्षितारौ चतुरक्षौ पथिषदि नृचक्षसाम्। ताभ्यां राजन् परिधेहि येनं स्वस्ति अस्मानमीवं च धेहि। पुरूणसौ असुतृपौ दुम्बलौ यमस्य दूतौ चरतो जनावनुम्। तौ अस्मभ्यं दृशये सूर्याय पुनर्दातां वसुमध्येह भद्रम्। सोम एकेभ्यः पवते घृतमेक उपासते, एभ्यो मधु प्रधावति तांश्चिदेवापि गच्छताम्। ये चित्पूर्वऋतसातारितजातारितावृधम् ऋषींस्तपस्वतो यम तपोजामभिगच्छतात्। तपसा ये अनाधृष्यास्तपसा ये स्वर्ययो तपो ये चक्रिरे महस्ताश्चिदेवापि गच्छतात्। ये युध्यन्ते प्रधनेषु शूराशो ये तनुत्यजम् ये वा सहस्रदक्षिणास्ताश्चिदेवापि गच्छताम्। सहस्रणीथा कवयो ये गोपायन्ति सूर्यम् ऋषीन् तपस्वतो यम तपोजामपि गच्छतात्। स्योनास्मै भव पृथिवी अनृक्षरा निवेशनीं यच्छास्मै शर्म सप्रथाहम्। असम्बाधे पृथिव्या उरौ लोके निधीयस्व स्वधायाश्चकृषे जीवन्तास्ते सन्तु मधुश्च्युतः। वयामि ते मनसा मनम् इहेमान् गृहान् उपजुजुषाण एहि संगच्छस्व पितृभिः संयमेन स्योनास्त्वा वाता उपवन्तु शग्माम्। उत्त्वा वहन्तु मरुत उदवाहा उदप्रुतः अजेन कृण्वन्तः शीतं वर्षेणोक्षन्तु बालितीम्। उदौहम् आयुरायुषे क्रत्वे दक्षाय जीवसे स्वान् गच्छतु ते मनो अधा पितुरिरुपौद्रवम्। माते मनो मासोर्माङ्गानां मारसस्य ते माते हास्ततन्वः किञ्चनेहम्। मा त्वा वृक्षः संबाधिष्ठ मा देवी पृथिवी मही लोकं पितृषु वित्सु वैधस्व यमराजसु। यत्ते अङ्गं अतिहितं पराचय्यपानः प्राणो यौ वा ते परेतम् तत्ते संगत्य पितरः सनीडाघासाद्घासं पुनरावेशयन्तु। अपेमं जीवा अरुधन् गृहेभ्यस्तं निर्वहत परिग्रामादितः मृत्युर्यमस्यासीद्दूतः प्रचेता असून् पितृभ्यो गमयां चकार। ये दस्य वा पितृषु प्रविष्टा जातिमुखा आहुताश्चरन्ति परापुरो निपुरो ये भरन्ति अग्निष्टानस्मात् प्रथमाति यज्ञा। संविशन्तु इह पितरः स्वानः स्योनं कृण्वन्तः प्रतिरन्त आयो तेभ्यः शकेम हविषा नक्षमाणा ज्योग्जीवन्तः शरदः पुरुचीः। यां ते धेनुं निप्रीणामि यं ते क्षीर ओदनम् तेना जनस्यासो भर्ता योऽत्रासदजीवनः। अश्वावतीं प्रतरया ससेवार्क्षाकं वा प्रतरं नवीया यस्त्वा जघानबध्यसो अस्तु मासो अन्यद्विदत भागधेयम्। यमः परो वरो विवस्वान् ततः परं नाति पश्यामि किञ्चन। यमे अध्वरो अधिवे निविष्टो भुवो विवस्वानन्वाततानम्। अपागूहन्नमृतां मर्तेभ्यः कृत्वा सवर्णामदधुर्विवस्वते उताश्विनावभरद्यत्तदासीदजहादुद्वा मिथुना शरण्यो। ये निखाता ये परोप्ता ये दग्धा ये चोद्धिताम् सर्वांस्तानग्न आवह पितॄन् हविषे अत्तवे। ये अग्निदग्धा ये अनग्निदग्धा मध्ये दिवः स्वधया मादयन्ते। त्वं तान् वेत्थ यदि ते जातवेदः स्वधया यज्ञं स्वधितिं जुषन्ताम्। शं तपमातितपो अग्ने मा तन्वं तपः। वनेषु शुष्मो अस्तु ते पृथिव्यामस्तु यद्धरः। ददामि अस्मावसानमेतद्य एष आगन्मम चेदभूदिहम्। यमश्चिकित्वान् प्रत्येतदाह ममैव आय उपतिष्ठतामिह। इमां मात्रां मिमीमहे यथा परं न मासातै शते शरत्सु नो पुराम्। प्रेमां मात्रां मिमीमहे यथा परं न मासातै शते शरत्सु नो पुराम्। अपेमां मात्रां मिमीमहे यथा परं न मासातै शते शरत्सु नो पुराम्। भीमां मात्रां मिमीमहे यथा परं न मासातै शते शरत्सु नो पुराम्। निरिमां मात्रां मिमीमहे यथा परं न मासातै शते शरत्सु नो पुराम्। उदिमां मात्रां मिमीमहे यथा परं न मासातै शते शरत्सु नो पुराम्। समिमां मात्रां मिमीमहे यथा परं न मासातै शते शरत्सु नो पुराम्। अमासि मात्रां स्वर्गाम् आयुष्मान् भूयासं यथा परं न मासातै शते शरत्सु नो पुराम्। ॐ प्राणो अपानो व्यान आयुश्चक्षुः दृशये सूर्याय। अपरिपरेण पथायमराज्यः पितॄन् गच्छ। ये अग्रवाशशमाना परेर्हित्वा द्वेषांसि अनपत्यवन्तः। तेद्यामुदादित्या विदन्त लोकं नाकस्य पृष्ठे यदिध्यानम्। उदन्वती द्यौ अवमापीलुम् अतीति मध्यमां तृतीयाः प्रद्यौरिति यस्यां पितर आसते। येन पितुः पितरो ये पितामहाय आविविशुः उर्वन्तरिक्षम्। य आक्षियन्ति पृथिवीमुतद्यां तेभ्यः पितृभ्यो नमसा विधेम। इदमिद्वाउ नाम परं दिवि पश्यसि सूर्यं माता पुत्रं यथासि चाभ्येनं भूम ऊर्णुहि। इदमिद्वाउ नापरं जरसि अन्यदितो परं जायापतिमिव वाससाभ्येनं भूम ऊर्णुहि। अभितोर्णोमि पृथिव्या मातुर्वस्त्रेण भद्रयाम्। जीवेषु भद्रं तन्मयि स्वधा पितृषु स्वात्वयि। अग्निशोमा पथि कृता स्योनं देवेभ्यो रत्नं ददथुर्विलोकम्। उपप्रेष्यन्तं पूषणं यो वहात्यञ्जयो नाद्यै पथिभिस्तत्र गच्छतम्। पूषा त्वेष्यावयतु प्रविद्वानष्टपशुर्भुवनस्य गोपाम्। सत्त्वैतेभ्यः परिददत् पितृभ्यो अग्निर्देवेभ्यः सुविदत्रियेभ्यः। आयुर्विश्वायो परिपातु त्वा पूषा त्वा पातु प्रपथे पुरस्तात्। यत्रासते सुकृतो यत्र त ईयुस्तत्र त्वा देवः सविता दधातु। इमौ युनज्मिते वह्ने असुनीताय बोढवे। ताभ्यां यमस्य साधनं समितिश्चावगच्छताम्। एतत्त्वा वास प्रथमं वागन्नपैतो धिययदिहा विभापुराम्। इष्टापूर्तम् अनुसङ्क्राम विद्वान् यत्र ते दत्तं बहुधा विबन्धुषुः। अग्नेर्वर्म परिगोभिर्व्ययस्व सम्प्रोर्णुष्व पीवसा मेदसा च। नीत्वा धृष्णुर्हर्षायर्हिषाणो दध्रिङ्विधक्षन् पर्यङ्खयातैः दण्डं हस्तादाददानो गतासो सह श्रोत्रेण वर्चसा बलेन। अत्रैव त्वमियं वयं सुवीरा विश्वामृधोऽभिमातीर्जयेम। धनुर्हस्तादाददानो मृतस्य स क्षत्रेण वर्चसा बलेन। समागृभाय वसुभूरि पुष्टमर्वाङ् त्वयि उपजीव जीवलोकम्। ॐ इयं नारी पतिलोकं वृणाना निपद्यत उपत्वामर्त्यप्रेतं धर्मं पुराणम् अनुपालयन्ति तस्यै प्रजां द्रविणं चेह धेहि। उदीर्ष्वनार्यभिजीवलोकं गतासु मेतम् उपशेषीयैः हस्तग्राभस्य दिदिशोस्तवेदं पत्युर्जनित्वम् अभिसम्बभूथ। अपश्यं युवतिं नीयमानां जीवां मृतेभ्यः परिणीयमानाम् अन्धेन यत्तमसा प्रावृतासीत् प्राक्तोऽपाचीमनयं तदेनाम्। प्रजानत्यग्ने जीवलोकं देवानां बन्धामनुसञ्चरन्ति अयं ते गोपतिस्तं जुषस्व स्वर्गं लोकम् अधिरोहयैनम्। उपद्यामुपवेतसं नत्वरो नदीनाम् अग्ने पित्तम् अपामसीं यं त्वमग्ने समदहस्तमुनिर्वापया पुनः क्याम्बूरत्र रोहतु षण्डदुर्वावल्कषाम्। इदं त एकं परौत एकं तृतीयेन ज्योतिषा संविशस्व संवेशनस्तन्वाचारुरेधि प्रियो देवानां परमे सधस्थे। उत्तिष्ठ प्रेहि प्रद्रवौक कृणुष्व सलिले सधस्थे तत्र त्वं पितृभिः संविदानः संसोमेन मदस्सु संसुधाभिः। प्रच्वयस्व तन्वं संभ्रमरस्व माते गात्राभिहायिनो शरीरम् मनोनिविष्टं मनुषं विशस्व यत्र भूमेर्जुषसे तत्र गच्छ। वर्चसा मां पितरः सौम्यासो अञ्जन्तु देवा मधुना घृतेन चक्षुषे मा प्रतरं धारयन्तो जरसे मा जरदष्टिं वर्धन्तु। वर्चसा मां समनक्तु अग्निर्मेधां मे विष्णुर्न्यनक्तु वासन् रयिं मे विश्वे नियच्छन्तु देवाः स्यो नामापवनै पुनन्तु। मित्रावरुणा परिमामधातामादित्यामाश्वरवो वर्धयन्तु। वर्चो म इन्द्रो न्यनक्तु हस्तयोर्जरदष्टिं मा सविता कृणोतु। यो ममार प्रथमो मर्त्यानां यः प्रेयाय प्रथमो लोकमेतं वैवस्वतं संगमनं जनानां यमं राजानं हविषा सपर्यतम्। परायात पितर आशयाताथं यातायं वो यज्ञो मधुना समक्तः। दत्तो अस्मभ्यं द्रविणेह भद्रं रयिं च नः सर्ववीरं दधात। कण्वः कक्षीवान् पुरुमीडो अगस्त्य शावाश्वासो भर्यर्चानां विश्वामित्रो अयं जमदग्निरत्रिरवन्तु नः कश्यपो वामदेवाः। विश्वामित्र जमदग्ने वसिष्ठ भरद्वाज गौतम वामदेवं शर्दिर्नो अत्रिरग्रभीन्नमोभिः सुशंसाश पितरो मृडतानः। कस्ये मृजाना अतियन्ति रिप्रमायुर्दधाना प्रतरं नवीयम् आप्यायमानाः प्रजया धनेनाधस्यामसुरभयो गृहेषु। अञ्जते व्यञ्जते समञ्जते क्रतुं रिहन्ति मधुनाभ्यञ्जते सिन्धोरुच्छ्वासे पतयन्तमुक्षणं हिरण्यपावाः पशुमक्षु गृह्णते। यद्वो मुद्रं पितरः सौम्यं च तेनोऽसचध्वं स्वयशो हि भूतां ते अर्वाणः कवया आशृणोत सुविदत्रा विदथे हूयमानाहम्। ये अत्रयो अङ्गिरसो न भग्वा इष्टावन्तो रातिशाचो दधानाम् दक्षिणावन्तः सुकृतो यौ स्थादियस्मिन् बर्हिषि मादयध्वम्। अथा यथा न पितरः परासः प्रत्नासो अग्नरितमाशशानाः शुचिदयन्तीध्यदा उक्थशाशाक्षामाभिन्दन्तो अरुणीरपब्रन् सुकर्माण सुरुचो देवयन्तो अयो न देवा जनिमाधमन्ताम् शुचन्तो अग्निं वामृधन्त इन्द्रमुर्वी गव्यां परिषदं नो अक्रन् आयुथेव क्षुमति पश्वो अख्यं देवानां जनिमानि उग्रहम् मर्तासश्चिदुर्वशीरकृप्रन् वृष्टेदर्य उपरस्य आयोः अकर्म ते स्वपसो अभूमरितमं वस्रवौषसो विभाति विश्वं तन्भद्रं यदवन्ति देवा बृहद्वदेम विदथे सुवीराः। इन्द्रो मामरुत्वान् प्राच्या दिश पातु बाहुच्युता पृथिवी द्यामिवोपरि लोककृता पथिकृतो यजामहे ये देवानां हुतवाघा इहस्थः। धाता मा निर्ऋत्या दक्षिणाया दिशः पातु बाहुच्युता पृथिवी द्यामिवोपरि लोककृता पथिकृतो यजामहे ये देवानां हुतभागा इहस्थः। अदितिम् आदित्यै प्रतीच्या दिशः पातु बाहुच्युता पृथिवी द्यामिवोपरि लोककृता पथिकृतो यजामहे ये देवानां हुतभागा इहस्थः। सोमो मा विश्वैर्देवै उदीच्या दिशः पातु बाहुच्युता पृथिवी द्यामिवोपरि लोककृतः पथिकृतो यजामहे ये देवानां हुतभागा इहस्थः। धर्ता हत्वा धरुणो धारयाता ऊर्ध्वं भानुं सविता द्यामिवोपरि लोककृतः पथिकृतो यजामहे ये देवानां हुतभागा इहस्थः। प्राच्यां त्वादिशि पुरा संवृता स्वधायामा दधामि बाहुच्युता पृथिवी द्यामिवोपरि लोककृतः पथिकृतो यजामहे ये देवानां हुतभागा इहस्थः। दक्षिणायां त्वादिशि पुरा संवृता स्वधायामा दधामि बाहुच्युता पृथिवी द्यामिवोपरि लोककृतः पथिकृतो यजामहे ये देवानां हुतभागा इहस्थः। प्रतीच्यां त्वादिशि पुरा संवृता स्वधायामा दधामि बाहुच्युता पृथिवी द्यामिवोपरि लोककृतः पथिकृतो यजामहे ये देवानां हुतभागा इहस्थः। उदीच्यां त्वादिशि पुरा संवृता स्वधायामा दधामि बाहुच्युता पृथिवी द्यामिवोपरि लोककृतः पथिकृतो यजामहे ये देवानां हुतभागा इहस्थः। ध्रुवायां त्वादिशि पुरा संवृता स्वधायामा दधामि बाहुच्युता पृथिवी द्यामिवोपरि लोककृतः पथिकृतो यजामहे ये देवानां हुतभागा इहस्थः। ऊर्ध्वायां त्वादिशि पुरा संवृतः स्वधायामा दधामि बाहुच्युता पृथिवी द्यामिवोपरि लोककृतः पथिकृतो यजामहे ये देवानां हुतभागा इहस्थः। धर्तासि धरुणोऽसि वंसगोऽसि उदपूरसि मधुपूरसि वातपूरसि इतश्च मामुतश्च तां यमेव यतमाने यदैतं। प्रभां भरन्मानुषा देवयन्तो आसीदतां स्वमुलोकं विधाने। श्वासस्थे भवतमिन्दवेने युजे वां ब्रह्मपूर्व्यं नमोभिः। विश्लोक एति पथ्येव सूरे शृण्वन्तु विश्वे अमृतास एत। त्रीणि पदानि रूपोऽन्वरोहच्चतुष्पदीम् अन्वैतद्व्रतेन अक्षरेण प्रतिमिमीते अर्कमृतस्य नाभौ अभिसम्पुनातिः। देवेभ्यः कमवृणीत मृत्युं प्रजायै कममृतं नावृणीत। बृहस्पतिर्यज्ञम् अनुतर्षिः प्रियां यमस्तन्वम् आरिरेच। त्वमग्न ईडितो जातवेदो अवाढव्यानि सुरभीणि कृत्वा प्रादाः पितृभ्यः स्वधया ते अक्षन्नद्धि त्वं देव प्रयता हवींषिः। आसीनासो अरुणीनामुपस्थे रयिं धत्त दाशुषे मर्त्याय। पुत्रेभ्यः पितरस्तस्य वस्व प्रयच्छत त इहोर्जं दधात। अग्निष्वात्ता पितर एह गच्छत सदसदः सदथ सुप्रणीतयः। अत्तो हवींषि प्रयतानि बर्हिषि रयिं च नः सर्ववीरं दधात। उपहूतानः पितरः सोम्यासो बर्हिष्येषु निधिषु प्रियेषु। त आगमन्तु त इह शृण्वन्तु अधिब्रुवन्तु देवन्तु अस्मान्। ये नः पितुः पितरो ये पितामहानुजहिरे सोमपीथं वसिष्ठाः। तेभिर्यमः संरराणो हवींषि उशन्नुषद्भिः प्रतिकाममत्तुः। ये तातृषुर्देवत्रा जेहमाना होत्राविदः स्तोमतष्टाशो अर्कैः। आग्नेयाहि सहस्रं देववन्दैः सत्यैः कविभिर्ऋक्वभिर्घर्मसद्भिः। ये सत्यासो हविरदो हविष्पा इन्द्रेण देवैः सरथं तुरेण। आग्नेयाहि सुविदत्रेभिरर्वाङ् परैः पूर्वेभिर्ऋषिभिर्घर्मसद्भिः। उपसर्पमातरं भूमिं एताम् उरुव्यचसं पृथिवीं सुषेवाम्। ऊर्णं मृदाः पृथिवी दक्षिणावत एषा त्वा पातु प्रपथे पुरस्तात्। उच्छ्वञ्चस्व पृथिवीमानि बाधथा सूपायनास्मै भव सूपसर्पणाम्। माता पुत्रं यथा सिचाभ्येनं भूम ऊर्णुहि। उच्छ्वञ्चमाना पृथिवी सुतिष्ठतु सहस्रं मित उपवाहि श्रयन्ताम्। ते गृहासो घृतश्च्युतः स्योना विश्वाहास्मै शरणा सन्त्वत्र। उत्ते स्तभ्नामि पृथिवीं त्वत्परीमं लोकं निदधन्मोऽहमृषम्। एतां स्थूणां पितरो लुहारयन्ति ते तत्र यमः साधना ते कृणोतु। इममग्ने चमसं मा विजिभवरा प्रियो देवानामुत सोम्यानाम्। अयं यश्चमसो देवपानस्तस्मिन् देवामृतामादयन्ताम्। अथर्वा पूर्णं चमसं यदिन्द्राय आविर्भवाजिनीवते। तस्मिन् कृणोति सुकृतस्य भक्ष्यं तस्मिन्निन्दो पवते विश्वदानीम्। यत्ते कृष्णः शकुन आतुतोदपिपीलः सर्प उत वा श्वापदम्। अग्निष्टत् विश्वागगदं कृणोतु सोमश्च यो ब्राह्मणा आविवेश। पयस्वतीरोषधया पयस्वान्मामकं पयः। अपां पयसो यत्पयस्तेन मा सह शुम्भतु। इमा नारी अविदभा सुपत्नीराञ्जनेन सर्पिषा संस्पृशन्ताम्। अनश्रवो अनमीवा सुरत्ना आरोहन्तु जनयो योनिमग्रे। सङ्गच्छस्व पितृभिः संयमेनेष्टापूर्तेन परमे व्योमन्। हित्वावद्यं पुनरस्तमेहि संगच्छतां सन्वासुवर्चा येन पितुः पितरो ये पितामहाय आविविशुर्उर्वन्तरिक्षम् तेभ्यः स्वराडसु नीतिर्नो अद्यथामशं तन्वकल्पयाति। शं ते नीहारो भवतु शं ते पृष्वापशीयतां शीतिके शीतिकावति ह्लादिके मण्डूकी अप्सु शम्भुवः इमं स्वग्निं शमय। विवस्वान्नो अभयं कृणोतु य सुत्रामाजीरदानुः सुदानुः। इहे मे वीरावहवो भवन्तु गोमद् अश्रुवन्मय्यमस्तु पुष्टम्। विवस्वान्नोऽमृतत्वे दधातु परैतु मृत्युरमृतं न एतु। इमान् रक्षतु पुरुषानाजरिम्णो मोष्वेषामसवोऽयमङ्गु। यो दध्रेऽन्तरिक्षेण मह्ना पितॄणां कवे प्रमतिर्मतीनां तमर्चत विश्वमित्राः विर्भीसनोऽयमा प्रतरं जीवसेधान्। आरोहत दिवम् उत्तमां ऋषयो मा बिभीतनम् सोमपः सोमपायिनैदं वः क्रियते हविरघन् ज्योतिरुत्तमम्। प्रकेतुना बृहता भात्यग्निरारोदसी वृषभोरोरवीति दिवश्चिदन्तां दुपवामुदा नट् अपामुपस्थे महिषो ववर्धाम्। नाके सुपर्णमुपयत्पतन्तं हृदावेनन्तोऽभ्यचक्षतत्वा हिरण्यपक्षं वरुणस्य दूतं यमस्य योनौ शकुनं भुरण्युम्। इन्द्रक्रतुं न आभर पिता पुत्रेभ्यो यथा शिक्षाणोऽस्मिन् पुरुहूत यामनि जीवा ज्योतिरशीमहि। अपूपापिहितान् कुम्भान्यास्ते देवा अधारयन् ते ते सन्तु स्वधावन्तो मधुमन्तो घृतश्च्युतः। यास्ते धानानुकिरामि तिलमिश्रा स्वधावति तास्ते सन्तु विव्हि प्रभ्वीस्तास्ते यमो राजानुमन्यताम्। पुनर्देहि वनस्पते य एष निहितस्त्वयि यथा यमस्य साधन आसातै विदथा वदन्। आरभस्व जातवेदस्तेजस्वध्वरोऽस्तु ते शरीरम् अस्य संदहाथैनं धेहि सुकृतामुलोके। ये ते पूर्वे परागता अपरे पितरश्च ये तेभ्यो घृतस्य कुल्यैतु शतधारा व्यन्दति। एतदारोहव उन्मृजान स्वाइह बृहदुदीदयन्ते अभिप्रेहि मध्यतो मापहष्ठां पितॄणां लोकं प्रथमो यो अत्र। ॐ आरोहत जनित्रीं जातवेदसा पितृयाणैः सम्ब आरोहयामि। अवाढव्येषितो हव्यवाह ईजानं युक्ता सुकृतां धत्तलोके। देवायज्यं मृतवा कल्पयन्ति हवे पुरोडाशं सृचो यज्ञायुधानीं तेभिर्याहि पथिभिर्देवयानैर्यैरीजाना स्वर्गं यन्ति लोकम्। ऋतस्य पन्थामनुपश्य साध्वङ्गिरसा सुकृतो येन यन्ति तेभिर्याहि पथिभिः स्वर्गं यत्रादित्या मधुभक्षयन्ति तृतीये नाके अधिविश्रयस्व। त्रयः सुपर्णा उपरस्य मायूनाकस्य पृष्ठे अधिविष्टपिष्टिताहं स्वर्गालोकामृतेन विष्ठा इषमूर्जं यजमानाय दुर्हाम्। जुहूर्दाधारद्यामुपभृतम् अन्तरिक्षं ध्रुवाम् दाधार पृथिवीं प्रतिष्ठाम् प्रतिमां लोकाघृतपृष्ठा स्वर्गाः कामं कामं यजमानाय दुर्हाम्। ध्रुव आरोह पृथिवीं विश्वभोजसम् अन्तरिक्षम् उपभृदाक्रमस्व। जुहूद्यां गच्छ यजमानेन साकं स्रुवेण वत्सेन दिशः प्रपीना सर्वाधुक्ष्व अवृणीयमानः। तीर्थैस्तरन्ति प्रवतो महीरिति यज्ञकृतः सुकृतो ये यन्ति। अत्रादधुर्यजमानाय लोकं दिशो भूतानि यदकल्पयन्त। अङ्गिरसामयनं पूर्वो अग्निरादित्यानामयनं गार्हपत्यो दक्षिणानामयनं दक्षिणाग्निः। महिमानमग्ने विरहितस्य ब्रह्मणा समङ्गः सर्व उपयाहि शग्मः। पूर्वो अग्निष्ट्वा तपतु शं पुरस्तात् पश्चात् तपतु गार्हपत्यम्। दक्षिणाग्निष्टे तपतु शर्म वर्मोत्तरतो मध्यतो अन्तरिक्षाद्दिशो दिशो अग्ने परिपाहि घोरात्। यूयमग्ने शन्तमाभिस्तनूभिरीजानमभिलोकं स्वर्गम् अश्वा भूत्वा पृष्टिवाहो वहाथ यत्र देवैः सदमादं वदन्ति। शमग्ने पश्चात्तपसं पुरस्तात् शतमुत्तरात् शमदरात्तपैनम्। एकस्त्रेधा विहितो जातवेद सम्यगेनं धेहि सुकृतामुलोके। शमग्नयः समिद्धा आरभन्तां प्राजापत्यं मेध्यं जातवेदसहं श्रितं कृण्वन्त इह मावचिक्षिपन्। यज्ञ इति विततः कल्पमान ईजानम् अभिलोकं स्वर्गम् तमग्नयः सर्वहुतं जुषन्तां प्राजापत्यं मेध्यं जातवेदसः श्रितं कृण्वन्त इह मावचिक्षिपन्। ईजानश्चितम् आरुक्षदग्निं नाकस्य पृष्ठात् दिवमुत्पतिष्यन् तस्मै प्रभाति नभसो ज्योतिषीमान् स्वर्गः पन्था सुकृते देवयानः। अग्निर्होताध्वर्युष्टे बृहस्पतिरिन्द्रो ब्रह्मा दक्षिणस्ते अस्तु। हुतोऽयं संस्थितो यज्ञ एति यत्र पूर्वम् अयनं हुतानाम्। ॐ अपूपवान् क्षीरवांश्चरुरेह सीदतु लोककृतः पथिकृतो यजामहे ये देवानां हुतभागा इह स्थः। अपूपवान् दधिवांश्चरुरेह सीदतु लोककृतः पथिकृतो यजामहे ये देवानां हुतभागा इह स्थः। अपूपवान् द्रप्सवान् चरुरेह सीदतु लोककृतः पथिकृतो यजामहे ये देवानां हुतभागा इह स्थः। अपूपवान् घृतवांश्चरुरेह सीदतु लोककृतः पथिकृतो यजामहे ये देवानां हुतभागा इह स्थः। अपूपवान् मांसवांश्चरुरेह सीदतु लोककृतः पथिकृतो यजामहे ये देवानां हुतभागा इह स्थः। अपूपवान् अन्नवांश्चरुरेह सीदतु लोककृतः पथिकृतो यजामहे ये देवानां हुतभागा इह स्थः। अपूपवान् मधुमांश्चरुरेव सीदतु लोककृतः पथिकृतो यजामहे ये देवानां हुतभागा इह स्थः। अपूपवान् रसवांश्चरुरेह सीदतु लोककृतः पथिकृतो यजामहे ये देवानां हुतभागा इह स्थः। अपूपवान् अपवांश्चरुरेह सीदतु लोककृतः पथिकृतो यजामहे ये देवानां हुतभागा इह स्थः। अपूपापिहितान् कुम्भान् यास्ते देवा धारयन् ते ते सन्तु स्वधावन्तो मधुमन्तो घृतश्च्युतः। यास्ते धानानुकिरामि तिलमिश्रः स्वधावती। तास्ते सन्तूध्वी प्रव्हीस्तास्ते यमो राजानुमन्यताम् अक्षितिं भूयसीं द्रप्सश्च स्कन्दपृथिवीमनुद्यामिमं च योनिं मनुयश्च पूर्वाः समानं योनिम् अनुसञ्चरन्तं द्रप्सं जुहोम्यग्नौ सप्तहोत्रा शतधारं वायुमर्कं स्वर्विदं नृचक्षुषस्ते अविचक्षते रयिम्। ये पृणन्ति च प्रचयच्छन्ति सर्वदा ते दुर्हते दक्षिणां सप्तमातरम्। कोशं दुहन्ति कलशं चतुर्बिलं इडां धेनुं मधुमतीं स्वस्तये। ऊर्जं मदन्तीं मदितिं जनेष्वग्ने माहिंसि परमे व्योमन्। एतत्ते देवः सविता वासो ददाति भर्तवे तत्त्वं यमस्य राज्ये वसानस्तार्प्यं चरः। धानाधेनुरभवत्सोऽस्यास्ति लोभव तां वै यमस्य राज्ये अक्षितामुपजीवति। एतास्ते असौ धेनवः कामदुघा भवन्तु एनीष्येनी स्वरूपा विरूपा तिलवत्सा उपतिष्ठन्तु त्वात्र। एनीर्धाना हरिणीष्येनी अस्य कृष्णा धाना रोहिणी धेनवस्ते तिलवत्सा ऊर्जमस्मै दुहाना विश्वाहा सन्तु मनपस्फुरन्तीः। वैश्वानरे हविरुदं जुहोमि साहस्रं शतधारमुत्सम् स बिभर्ति पितरं पितामहान् प्रपितामहान् बिभर्ति पिन्वमानः। सहस्रधारं शतधारम् उत्समक्षितं व्यच्यमानं सलिलस्य पृष्ठे ऊर्जं दुहानम् अनुपस्फुरन्तम् उपासते पितरः स्वधाभिः। इदं कसाम्बुचयनेन चित्तं तत्सजातावपश्येतेतम् मर्त्यो अयम् अमृतत्वं मेति तस्मै गृहान् कृणुत यावत्स बन्धोः। इहैवेधि धनसनिहिरिह चित्त इह क्रतुः इहैधि वीर्यवत्तरो वयोधा अपराहतः। पुत्रं पौत्रम् अभितर्पयन्ति आपो मधुमतीरिमा स्वधां पितृभ्यो अमृतं दुहाना आपो देवी उभयास्तर्पयन्तु। आपो अग्निं प्रहिणुत पितॄन् उपेमं यज्ञं पितरो मे जुषन्ताम् आसीनामूर्जमुपये सचन्ते तेनोरयिं सर्ववीरं नियच्छान्। समिन्धते अमर्त्यं हव्यवाहं घृतप्रियं सवेदनिहितान् निधीन् पितॄन् परावतो गतान्। यं ते मन्थं यमोदनं यन्मांसं निप्रीणामि ते ते सन्तु स्वधावन्तो मधुमन्तो घृतश्च्युतः। यास्ते धाना अनुकिरामि तिलमिश्रा स्वधावतीः तास्ते सन्तु द्वव्ही प्रव्हीस्तास्ते यमो राजानुमन्यताम्। इदं पूर्वम् अपरं नियानं येन ते पूर्वे पितरः परेताः पुरोगवा ये अभिशाचो अस्य ते त्वा वहन्ति सुकृतामुलोकम्। सरस्वतीं देवयन्तो हवन्ते सरस्वतीं अध्वरेतायमाने सरस्वतीं सुकृतो हवन्ते सरस्वती दाशुषे वार्यं दा। सरस्वतीं पितरो हवन्ते दक्षिणायज्ञम् अभिनक्षमाणाः आसद्यास्मिन् बर्हिषि मादयध्वं मनमीवाइष आधेहि अस्मे। सरस्वती या सरथं यथा योथोक्थैः स्वधाभिर्देवी पितृभिर्मदन्तिः। सहस्रार्घमिडोऽत्र भागं रायस्पोषं यजमानाय धेहि। पृथिवीं त्वा पृथिवीयामावेशयामि देवो नो धाता प्रतिराति आयु। परापरैता वसुविद्वो अस्त्वधामृतः पितृषु सम्भवन्तो। आप्रच्यवेथाम् अपतन्मृजेथां यद्वामं भिभात्रोचुः। अस्मादेतमग्नौ तद्वशीयो दातुः पितृषु इह भोजनौ मम। एयमगन् दक्षिणा भद्रतो नोऽनेन दत्ता सुदुघा वयोधाः। यौवने जीवानुपपृञ्चन्ति जरा पितृभ्य उपसम्परायणम् आदिमान्। इदं पितृभ्यः प्रभरामि बर्हि जीवं देवेभ्य उत्तरं स्तृणामि। तदारोह पुरुषमेध्यो भवन् प्रतित्वा जानन्तु पितरः परेतम्। एदं बर्हिरसदो मेध्यो अभू प्रतित्वा जानन्तु पितरः परेतम्। यथा परुतन्वं संभरस्व गात्राणि ते ब्रह्मणा कल्पयामि। पर्णो राजा पिधानं चरूणामूर्जो बलं सहयोजो न आगन्। आयुर्जीवेभ्य विदधत् दीर्घ आयुत्वाय शतशारदाय। ऊर्जो भागो य इमं जजान अश्मान्नाजानमाधिपत्यं जगाम। तमर्चत विश्वमित्राहविर्भिः स नो यमः प्रतरं जीवसेधात्। यथा यमाय हर्म्यम् अवपन् पञ्चमानवाः एवावपामि हर्म्यं यथा मे भूरयो सतम्। इदं हिरण्यं बिभ्रिः यत्ते पिता विभः पुरा स्वर्गं यतः पितुर्हस्तं निर्मृड्ढि दक्षिणम्। ये च जीवा ये च मृता ये जाता ये च यज्ञाः तेभ्यो घृतस्य कुल्यैतो मधुष्धारा विन्दते। वृषामतीनां पवते विचक्षणः शूरोऽह्नां प्रतरीतोषां दिवः। प्राणः सिन्धूनां कलशामचिक्रदत् इन्द्रस्य हार्दिम् आविशन्मनीषया। त्वेषस्ते धूम ऊर्णोतु दिविशं शुक्र आततः। सूरो नहि द्युता त्वं कृपा पावक रोचसे। प्रवाहेतीन्दुरिन्द्रस्य निष्कृतिं सखा सख्युर्न प्रमिनाति सङ्गिरः। मर्य इव योषा समर्षसे सोमः कलशे शतयामनापथा। अक्षन्नमीमदन्तैहव प्रिया अधूषत अस्तोषत स्वभानवो विप्रायविष्ठ्या ईमहे। आयात पितरः सौम्यासो गम्भीरैः पथिभिः पितृयाणैः। आयुरस्मभ्यं दधतः प्रजां च रायश्च पोषैरभिन सचध्वम्। परायात पितरः सौम्यासो गम्भीरैः पथिभिः पूर्याणैः। अधामासि पुनरायात नो गृहान् हविरत्तुं सुप्रजसः सुवीराः। यद्वो अग्निरजहादेकमङ्गं पितृलोकं गमयञ्जातवेदाः। तद्व एतत् पुनराप्याययामि साङ्गा स्वर्गे पितरो मादयध्वम्। अभूद्दूतः प्रहितो जातवेदाः सायं न्यह्न उपवन्द्यो नृभिः। प्रादापितृभ्यः स्वदया ते अक्षन्नद्धि त्वं देव प्रयता हवींषिः। असौ हा इह ते मनः ककुत्सलमिव जामयम् अभ्येनं भूम ऊर्णुहि। शुम्भन्तां लोकाः पितृषदने त्वा लोक आसादयामि। ये अस्माकं पितरस्तेषां बर्हिरसि उदुत्तमं वरुणपाशमस्मद्वाधमं विमध्यमं श्रथाय अधावयमादित्यव्रते तवानागसो अदितये स्याम। प्रास्मत्पाशान् वरुणमुञ्च सर्वान् यै समामे बध्यते यैर्व्यामे। अधा जीवेम शरदं शतानि त्वया राजन् गुपिता रक्षमाणाः। अग्नये कव्यवाहनाय स्वधा नमः। सोमाय पितृमते स्वधा नमः। पितृभ्यः सोममद्भ्यः स्वधा नमः। यमाय पितृमते स्वधा नमः। एतत्ते प्रततामह स्वधा ये च त्वामनु। एतत्ते ततामह स्वधा ये च त्वामनु। एतत्ते ततस्वधाम्। स्वधा पितृभ्यः पृथिविषद्भ्यः। स्वधा पितृभ्यो अन्तरिक्षषद्भ्यः। स्वधा पितृभ्यो दिविषद्भ्यः। नमो वः पितर ऊर्जे नमो वः पितरो रसाय। नमो वः पितरो भामाय नमो वः पितरो मन्यवे। नमो वः पितरो यद्घोरं तस्मै नमो वः पितरो यत्क्रूरं तस्मै। नमो वः पितरो यच्छिवं तस्मै नमो वः पितरो यत्स्योनं तस्मै। नमो वः पितरः स्वधा वः पितरः। ये अत्र पितरः पितरो ये अत्र यूयं स्थ युष्मास्ते अनुयूयं तेषां श्रेष्ठा भूयास्थ। य इह पितरो जीवा इह वयं स्मः अस्मास्तेनु वयं तेषां श्रेष्ठा भूयास्म। आत्वाग्न इधीमहि द्युमन्तं देवाजरं यद्घ साते पनीयसी समिद्दीदयदिद्यभिः इषं स्तोतृभ्य आभर। चन्द्रमा अप्सुवन्तरा सुपर्णो धावते दिवि नवो हिरण्यनेमयः पदं विन्दन्ति विद्युतो वित्तं मे अस्य रोदसी। ॐ इति अथर्ववेदसंहितायां पितृसूक्तमन्त्राः इति अष्टादशं काण्डम्। ॐ।